गणेशपुराणं क्रीडाखण्ड 39 विरोचनवधः। कवच मया ज्ञप्त कश्यपोऽसौ सृष्टिं नानाविधां कुरु स विनीतो महाज्ञानी भूत भविष्यवेत्। अतिवैश्वानररवि तेजासुतपसां निधिः सृष्टिसामर्थ्यसम्प्राप्तो ततापसुमहत्तपः। षडक्षरेण मन्त्रेण ध्यात्वा देवं गजाननं दिव्यवर्षसहस्रान्ते स देवो वरदोऽभवत्। ईप्सितानस्य सर्वान् स ददौ नानावशान् शुभान्। ततोऽसौ मनसा यद्यत् अकल्पयत् लाघवात् तदग्रे पश्यति स्म वरदान प्रभावतः। 14 पत्नीषु ऋतुदानादनेकधा चकार तेजसा सर्वं जगत्स्थावरजङ्गमम्। तासु श्रेष्ठे च 2 पत्न्यो दित्यदितीति नामतः। अदित्यापि तपस्तप्तं विष्णुप्रीणन हेतवे संवत्सराणामयुतं ततस्तुष्टो जनार्दनः। जगत्या पालनायासौ धर्मसंस्थापनाय च शक्रादितत्सुतानां च दुष्टानां निग्रहाय च पुत्रतामगमत्तस्यास्तया पूर्वं प्रसादितः। अथ सा स्वामिनं प्राह दितिर्होमाय सादरम्। ऋतुं मे देहि भगवन् भदते मदनानलः। इत्याकर्ण्ये वचस्तस्य मुनिस्तां प्राह सादरम्। अयं कालो घोररूपो होमकाल उपस्थितः। क्षणमाचर धैर्यं त्वं पश्चाद्रंस्ये त्वया सह। अस्मिन् काले भवेद्दुष्टम् अपत्यं देवधर्मधृक्। इति स्वामी वच श्रुत्वा हस्ते धृत्वा ननामतम्। उवाच रक्तनयना दग्धकामा जगत्त्रयम्। इदानीमेव मे वाञ्छा न कृता चेत्त्वया मुने। देहत्यागं करिष्यामि विह्वला मदनाग्निना। यथा तथास्तां दैवान्मे अपत्यं देवधर्मधृक्। इति तद्वचनं श्रुत्वा शरणागतवत्सलः ददामृतं तदा तस्य होमं स्नात्वा चकारः। ततश्चास्य सुतो जज्ञे हिरण्याक्षो महाबलः। हिरण्यकशिपुश्चोभौ चेरतुस्तप उत्कटम्। पञ्चाक्षरं महामन्त्रं पितुस्तो बहुवत्सरम्। एकाङ्गुष्ठस्थितो वायुम् अत्र भक्षौ स वल्मीको। अथाययो महादेवो वरं दातुं कृपानिधिं तुष्टुवतुस्ततस्तं तौ भक्त्या देवं त्रिलोचनम्। कृताञ्जलि पुटौ चोभौ
प्रणिपात पुरस्सरम् यथाशक्ति यथा ज्ञानं तद्दर्शन स्फुरन्मति यो देवो वृषभाहनो दशभुज चन्द्रार्धनागान्वितो नानारूपगणैर्गिरीन्द्रतनय युक्तो जगत्कारणम् यो व्याघ्राजिनकृत्तिमां स्त्रिनयनो यं शूलधृक्कामः भक्तेच्छापरिपूरणैकनिलयो धर्मार्थमोक्षप्रदः इति स्तुत्वा महादेवं सर्वव्यापिनमीश्वरम् नमश्चक्रतुर्देवं भक्तवाञ्छासुरद्रुमम् तावुवाच ततस्तुष्टो वृणुतं वरमित्यसा वृणुतस्तो वरान् देवात् अमृतिं यक्षरक्षसः किन्नरैर्मानुषश्रेष्ठः पिशाचैश्चारणादिभिः न शस्त्रैर्नार्द्रशुष्कैश्च जन्तुभिर्जलजैरपि स्थावरैर्जङ्गमरण्यैर्न दिवा न निशासु च न पृथिव्यां न चाकाशे नान्तराले तथोषसि तथेति तावुवाचेशस्तथा चान्तर्दधे हरः तदैव तावजयतां रोदसी च रसातलम् देवस्थानानि सर्वाणि बलादाक्रम्य तौ स्थिता हिरण्यकशिपुर्जातः प्रह्लादो नामतः तनयो विष्णुभक्तेषु गरीयान् वंशकण्टकः जपन्नारायणं देवं पित्रा सन्ताडितो भृशम् अनेकयातनायां स रक्षितोऽनेकधा जले स्थले विषादग्निर्विष्णुना करुणावत हिरण्यकशिपु सायं सर्वलोकभयङ्करः नारसिंहेन वपुषा नखरैः स विदारितः वाराहेण हतपूर्वो दंष्ट्रया वसुधाहृता विरोचन सुतस्तस्य बलिस्तस्याभवत्सुतः विरोचन सूर्यभक्तो मुक्कुटं प्राप्तवांस्ततः ऊचिवांस्तं च सप्ताश्वः पराहस्तो यदा स्पृश्येत् मुक्कुटस्य तदा ध्वंसो भविता नात्र संशयः स सूर्यवरदानेन चक्रे त्रिभुवनं वशे च्युतस्थानास्ततो देवा अच्युतं शरणं ययुः सच्चिन्तामहतीं कृत्वा निश्चयं नाद्य गच्छत ततस्तेन धृतं रूपं सर्वयोषेद्वरं स्त्रियः तेन तं रमायामास बहुकालं विरोचनम् ततः स सुरतं कर्तुम् उद्यतोऽभूत् को बुद्धिमान् ततस्तं सुदति प्राह ममैका वासनास्ति भोः अभ्यङ्गं कुरु पूर्वं त्वं ततो ईरंस्यसे मया इति श्रुत्वा स तद्वाक्यं कामासक्तोऽन्वमोदत उत्तार्य मुक्कुटं सात् मूर्ध्नि तैलं व्यमर्दयत् स तदा शतचूर्णोऽभूत्
तस्सारूप्यं स आप्तवान् सत्तदा शतचूर्णोऽभूत् तत्सारूप्यं स आप्तवान् इति श्रीगणेशपुराणे क्रीडाखण्डे बालचरिते विरोचनवधो नामैकोनत्रिंशोऽध्यायः।